कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः ॐ नमो भगवते वासुदेवाय चतुर्थनिष्कन्दः नवमोऽध्याय मैत्रेय उवाच त मुत्सन्नभया उरुक्रमे कृतावनामः प्रययुस्त्रिविष्टपं सहस्रशीर्षापि ततो गुरुत्मता मधोर्वनं भृत्यदिदृच्छया गतः स वैधिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडिप्रभम् तिरोहितं सहसैवोपलच्छ बहिः स्थितं तदवस्थं ददर्शा तद्दर्शनेनागतशाध्वशः चिता ववन्दताङ्गं विनमय्य दण्डवात् दृग्भ्यां प्रपश्यन् प्रपिबन्निवार्भकः चुम्बन्निवासे न भुजैर्वाश्लिषन् सतं विवच्छन्तमदद्विदं हरिः ज्ञात्वा स्य सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शबालं कृपया कपोले स वै तदैव प्रतिपादितां गिरं दैवीं परिज्ञात परात्मनिर्णयः तं भक्तिभावोऽभ्यग्रणादशत्वरं परे श्रुतोरुस्रवशं ध्रुवच्छितिः ध्रुव उवाच योऽन्तः प्रविश्य मम वाचमिमां प्रशुक्ताम् सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरण श्रवण त्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यशेषम् सृष्ट्वानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसुवद्विभाषे त्वद्दत्तया वयुनयेदमचष्ट विश्वं सुप्तप्रबुद्ध इव नाथ भवत्प्रपन्नः तस्यापवर्ग्यशरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्तबन्धो नूनं विमुष्टमतयस्तव माययाते ये त्वाम्भवाप्ययविमोक्षणमन्यहेतुः अर्चन्ति कल्पकतरुं कुळपोपभोग्य मिच्छन्ति यत्स्पर्शजं निरयेऽपि निर्णाम् या निर्वृतिस्तनुभृतां तव पादपद्म ध्यानाद्भवञ्जनकथा श्रवणेन वाशात् सा ब्रह्मणी स्वमहिमन्यपि नाथ मा भूत् किं त्वं पततां विमानात् भक्तिं मुहु प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहता ममलाशयानां येनाञ्जसोल्बलमुरुव्यसनं भवाब्धिं नेशे भवद्गुणकथामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमी समर्त्यम् ये चान्वद सुतसुहद्ग्रहवित्तदाराः ये त्वब्जनावभवदीयपदारविन्द सौगन्ध्यलुब्धहृदये सुकृतप्रसङ्गाः तिर्यङ्गद्विजसरि स्रपदेव दैत्यं मर्त्यादिभिः परिचितं सदसद्विशेषम् रूपं स्थविष्टमजते महदाद्यनेकं नातः परं परमवेद्मिनयत्र वादः कल्पान्त एतदखिलं सेते शेते पुमांसुद्रगणन्तसखस्तदङ्के यन्नाभिषिन्दुरुह काञ्चनलोकपद्मा का गर्भेद्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्ध विबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवास्त्रधीशः यद्बोध्यवस्थितमखण्डितया स्वदृष्ट्या दृष्टास्थितावधिमखो व्यतिरिक्त आसे यस्मिन् विरुद्धगतयो यनिशं पतन्ति विद्यादयो विविदिशत्तय आनुपुर्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाध्यम् आनन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवस्तव पादपद्मम् आशीस्तथानुभजतः पुरुषार्थमूर्तेः अप्पेव मार्य भगवान् परिपातिदीनान् वास्रेव वत्सकमनुग्रहकातरुस्मान् वा मैत्रेय उवाच अथाविष्टुत एवं वै सत्सङ्कल्पेन धीमता भृत्यानुरक्तो भगवान् प्रतिनन्दिदमब्रवीत् श्रीभगवानुवाच वेदाहं ते व्यवसितं हृदि राजन्यबालक तत्प्रयच्छामि भद्रं ते दुरापमपि शुभ्रता नान्यैरधिष्ठितं भद्र यद्भ्राजिष्णुध्रुवच्छिति यत्र यद ग्रहर्च ताराणाम् ज्योतिषां चक्रमाहितम् मेड्यां गोचक्रवस्थास्नो परस्तात्कल्पवाशिनां धर्मोऽग्निः कश्यपः शुक्रो मुनयो एव नौकशः चरन्ति दक्षिणीकृत्य भ्रमन्तो यत्सतारकः प्रस्थिते तु वनं पित्रा दत्त्वागां धर्मसंशयः षट्त्रिंशद्वर्षसाहस्रं रक्षता व्याहतेन्द्रियः त्वद्भ्रात्रर्युत्तमे नष्टे मृगयायां तु तन्मनः अन्वेषन्ती वनं माता दावाग्निं सा प्रवेच्छति इष्ट्वा मां यज्ञहृदयम् यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः शक्त्या अन्ते मां सस्मरिष्यसि ततो गन्तासि मत्स्थानं सर्वलोकनमस्कृतम् उपरिष्टाद्रिभ्यस्त्वं यतो नावर्तते गतः मैत्रेय उवाच इत्यर्चितः स भगवान् इति दिश्यात्मनः पदम् बालस्य पश्यतो धाम स्वमगाद्गरुणध्वज सोऽपि सङ्कल्पजं पादसेवो पादसेवोपशादितं प्राप्य सङ्कल्पनिर्वाणं नातिप्रीतोऽभ्यगात्पुरम् विदुर उवाच सुदुर्लभं यत् परमं पदं हरेर् मायाविनस्तचरणार्चनार्जितं लब्ध्वाप्यसिद्धार्थमिवैकजन्मना कथं स्वमात्मा न मैत्रेय उवाच मातुः सपत्न्याः वाग्वाणैर्हृदि विद्धस्तु स्मरन् नैच्छन्मुक्तिपतिर्मुक्तिम् तस्मात् तापमुपेवान् ध्रुव उवाच समाधिना नैकभवेन यत्पदम् विदुषनन्दादय ऊर्ध्वरेतशः मासैरहं मासैरहं भिरमोष्यपादयो छायामुपेत्या पगतः पृथं मते अहो बत ममानात्म्यं मन्दभाग्यस्य पश्यता भवच्छिदः पादमूलं गत्वा याचेयदन्तमात् मतिर्विदूषिता देवैः पतद्भिरसहिष्णुभिः यो नारदवचस्तथ्यं नाग्राहि समसत्तमः दैवीं मायामुपाश्रित्य प्रषुप्त इव भिन्नदृक् तप्ये द्वितीयेऽप्यसति भ्रात्रभ्रात्रभ्य हृदृजा मयैतत्प्रार्थितं व्यर्थं चिकित्सेव गतायुषी प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्छिदमया भवं भाग्यविवर्जितः स्वाराज्यं यच्छतो मौढ्यान् मानो मे विच्छितो बत ईश्वराक्षीणपुण्येन फलीकाराण्यवादनः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयुः रजोजुशस्तात भवादृशा जनाः वाञ्छन्ति तद्दास्य मृतेर्थमात्मनो यदृच्छया लब्धमनः समृद्धयः आकरण्यात्मजमायान्तं सम्परेत्य यथागतं राजानश्रद्धदेभद्रमभद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षिर्हर्षवेगेन धर्षितः वार्ताहर्तुरतिप्रीतो हारं महाधनं सदश्वं रथमारुह्य कार्तस्वर परिष्कृतं ब्राह्मणैः कुलवृद्धैश्च पर्यस्तो मात्यः शङ्खदुन्धुविनादेन ब्रह्मघोषेण वेणुभिः वे निश्चक्रामपुरात्तूर्णम् आत्मजा सुनीतिः सुरुचिश्चास्य महेशौरुक्मभूषते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजगमतुः तं दृष्टो पवनाभ्यास आयान्तं तर्शारथात् अवरुय्य नृपस्तूर्णम् आशाद्य प्रेमविह्वलः रे रे भे गजं दोर्भ्यां दीर्घोत्कण्ठ मनः स्वसन् विश्वक्सेनाघ्र संस्पर्श हताशेषागवन्धनम् अथा जिग्रन्मुहुर्मूर्ध्नि शीतैर्नयनवारिभिः स्नापयामासतनयं जातोद्दाम मनोरथः अभिवन्द्य पितुः पादा वासिर्विच्छा विमन्त्रितः न नाम मातरौ शीष्णा सक्तरथ संजनाग्रणी सुरुचिस्तम समुत्थाप्य पादावन तमर्भकम् परिस्वाद्याहं जीवेति वाष्पगदगदयागिरः यस्य प्रसन्नो भगवान् गुणैर्मेत्रादिभिर्हरिः तस्मै न मन्ति भूतानि निम्नमाप इव स्वयम् उत्तमश्च ध्रुवश्चोभाव अन्योन्यं प्रेम विवलौ अङ्गसङ्गादुत्पुलका वस्त्रौ गं मुहुरुहतु सुनीतिरस्य जननी णेभ्योऽपि प्रियं सुतम् उपगुह्य जहावादिं तदङ्गस्पर्श निर्वृता पयः स्तनाभ्यां शुश्राव नेत्रजैः सलिलैः शिवैः तदाभिषिच्यमानाभ्यां वीरवीरशुभो मुहुः तां स दिष्ट ते पुत्र आर्ति प्रतिल चि नो रक्षिताुव अभ्यर्चित नून भगवान्णता यदनुध्याशिनो धीरा मृत्यु जिग्यु सुदुर्जय लाल्यमानं जनैरव ध्रुवं स भ्रातरं नृपः आरोप्य करिणीं भ्रष्टः स्तूयमानो विशत्पुरं तत्र तत्रोपशङ्कृतैर्लसन्मकरतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपोतैश्च तद्विधैः नूतपल्लववासस्त्रडमुक्तादामविलम्बिभिः उपस्कृतं प्रतिद्वार मपां कुम्भै सदीपकैः प्राकारैर्गोपुरागारैः सातकुम्भ परिच्छदै सर्वतोऽलङ्कृतं श्रीमद् विमानशिखरद्युभिः मृष्टचत्वर मार्गं चन्दन चरचितं लाजाच्छतै पुष्पफलैस्त तण्डुलैर्बलिभिर्युतं ध्रुवाय पथि द्रष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाच्छत दद्यम्बु दूर्वापुष्पफलानि च उपजन्हु प्रयुञ्जाना वात्सल्यादाशिषः सती श्रवस्तद्वल्गु प्राविशद्भवनं पितुः महामळे भ्रातमये स तस्मिन् भवनोत्तमे लालितो नितरां पित्रा न्यवसद्दिवि देववत् पयफेन निवासय्या दान्तारुक्म परिच्छदः आसनानि महारहाणि यत्र रौक्मा उपष्करः यत्र इस्पटिक कुड्डेषु महामारक तेषु च मणिप्रदीपा आभान्ति ललनारत्नसंयुतः उद्यानानि च रम्याणि विचित्रैरमरद्रुमहि कूजद्भिहङ्ग मिथुनैर् गायन् मत्तमधुव्रतैः वाप्यो वैदुर्यशोपानः पद्मोत्पलकुमुद्वतिः हंसकारण्डवकुलैर्जुष्टाश्चक्राव्यसारसै उत्तानपादो राजर्षिः प्रभावं तनयस्य तं श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परं विच्छोडवयशन्तं च प्रकृतिनाम च शम्मतम अनुरक्त प्रजम राजा ध्रुवम चक्रे भूमहपतिम आत्मनाम च प्रवयशमा कलय विशांपतिह वनम विरक्तः प्रातिष्ठ बिम्र सन्नात्मनो गतिम इति जय जय श्रीमद्भागवते महापुराणे पारमहश्या चतुर्थस्कंदे ध्रुवराज्याभिषेकवर्णनमोत्सव श्रीकृष्णापणमस्तु ओम नमो भगवते वासुदेवाय ओम श्री परमात्मने नमः